ओम मुनित्रयं नमस्कृत्य सूक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र तद्धितप्रकरणे भवामः। तद्धितेष्वपि अपत्याधिकारप्रकरणं प्रचलति। तस्य प्रकरणस्य अस्माकं क्रमे नवमः पाठः गतपाठः प्रवृत्तः। तस्मिन् पाठे वयं तत्र समर्थानां प्रथमाद्वा इति सूत्रे तत्र प्रथमात् इति पदं कुतः पठितम् इत्यस्मिन् विषये विचारः कृतः। ततः अपि पूर्वं तदेव समर्थः पदविधिः इति परिभाषायाः अत्र प्रयोजनं दृष्टं। वस्त्रम् उपगोः अपत्यं चैत्रस्य इति। ततः प्रथमात् वा नाम समर्थानां प्रथमाद् वा इत्यत्र प्रथमात् इति कुतः उक्तं तत्र तस्य प्रयोजनं दृष्टम्। अपत्यवाचकात् षष्ठ्यर्थे यथा प्रत्ययः न स्यात्। उपगुः अपत्यं यस्य देवदत्तस्य सः देवदत्तः औपगवः एवं रीत्या अनिष्टता यथा न प्रसूयेत तदर्थं तत्र प्रथमात् इति ग्रहणं कर्तव्यम्। तदनन्तरं तस्मिन्नेव सूत्रे वाग्रहणं कुतः नाम पक्षे वाक्यमपि भवतु तदर्थं वाग्रहणं कर्तव्यम् इति अस्माभिः पठितं। ततः प्रकृते उपगोः अपत्यम् इति पक्षे षष्ठीसमासोऽपि भवति। अतः उपग्वपत्यम् इति रूपसाधनाय तत्र दैवयज्ञे शौची वृक्षे सात्यमुग्रिकाण्ठे विद्धिभ्योऽन्यतरस्याम् इत्यस्मात् सूत्रात् अन्यतरस्याम् इति अनुवर्तते। अतः अत्र पक्षे समासोऽपि भवति इति अस्माभिः दृष्टम्। नाम तत्र विकल्पेन एव तद्धिताः समासस्य बाधकाः भवन्ति अथवा तद्धितः समासस्य बाधकत्वेन अपवादत्वेन तिष्ठति इति। ततः परम् अस्माभिः आश्वपतः दैत्यः औत्सः स्त्रैणः पुंसनः इत्यादीनि रूपाणि अपि साधितानि। तदनन्तरम् अस्माभिः तत्र गोत्रसंज्ञाविषये पठ्यमानम् अस्ति। नाम गोत्रसंज्ञा का भवति नाम कस्य गोत्रसंज्ञा भवति, गोत्रं नाम किम् अत्र शास्त्रे तत् अस्माभिः पठ्यमानम् अस्ति। तस्य सूत्रस्य तत्र अर्थः अस्माभिः दृष्टः। एतावान् विषयः अस्माभिः गतपाठे पठितः। एवञ्च अधुना एषः दशमः पाठः तत्र भवति आरब्धः। दशमः एषः पाठः भवति। तस्मिन् पाठे इदानीं वयम् अग्रिमां पङ्क्तिम् आदाय व्याख्यायाः समन्वयनं कुर्मः। गतपाठे व्याख्यायाः अन्तिमा पङ्क्तिः एवमासीत्। तत्र कश्चन पक्षः आसीत्। नाम ननु आत्मजस्तनयः सूनुः सुतः पुत्रः स्त्रियां त्वमी आहुर्दुहितरं सर्वे अपत्यं तोकं तयोः समे इत्यादिकोशात् आपत्यशब्दस्य पुत्र एव रूढत्वात् कथम् अपत्यं पौत्रप्रभृति इति सामानाधिकरण्यम् इति चेत् मैवम् अपत्यशब्दो हि नात्मजपर्यायः किन्तु पुत्रपौत्रादिसन्ततिपर्यायः न पतन्ति नरके पितरो येन तत् अपत्यं। पङ्क्तिविंशति 30 इत्यादि सूत्रमेकं वर्तते। इति सूत्रे भाष्ये व्युत्पादितत्वात् तत्र भाष्ये अपत्यम् इत्यस्य अर्थः इत्थं व्युत्पादितः वर्तते अथवा अपत्यशब्दः तत्र एवं रीत्या व्युत्पादितः वर्तते। तस्य एवं तत्र अर्थः अवगन्तव्यः इति।
एतावान् तत्र विशेषः कश्चन अस्माभिः पठितः। नाम अपत्यशब्देन प्रकृते पुत्रपौत्रादयः गृह्यन्ते, पुत्रः एव गृह्यते इति न, पौत्रोऽपि गृह्यते इति। अपि च कुतः? यतः तत्र ऋषिणा स्वयमेव तस्य व्युत्पत्तिः काचित् उक्ता वर्तते। न पतन्ति नरके पितरः येन तद् अपत्यम् इति। पितृषु केवलः पिता एव न, तस्य पिता तस्य पिता तस्य पिता इति सर्वेपि पितृशब्दवाच्याः भवन्ति। अतः तस्मिन् एवं रीत्या व्युत्पादनं कृतं। ततः अग्रे किं कथयति? तथा च पौत्रादयः अपि पितामहादीनां नरकात् उद्धर्तारः इति तेषामपि अपत्यत्वम् अस्त्येव इति एको गोत्रे इति सूत्रे भाष्ये स्पष्टम्। एको गोत्रे अस्माभिः अचिरेण एव सूत्रम् अस्मिन्नेव प्रकरणे पठिष्यते, परन्तु भाष्ये एवं रीत्या तत्र स्पष्टतया उक्तं वर्तते। तत्र अयं सिद्धान्तः उक्तः वर्तते। नाम पौत्रादय न केवलं पुत्राः एव अथवा पुत्र एव तत्र नरकात् उद्धर्ता भवति, केषां? पितामहादीनाम् अथवा पितॄणाम्, एवं खलु। परन्तु पौत्रादयोपि पितामहादीनां नरकात् उद्धर्तारः भवन्त्येव इति तेषाम् अपि तत्र अपत्यत्वं भवत्येव इति। समीचीनं। नाम तेन तर्हि एवं भाष्यप्रामाण्येन किं सिद्धं? नाम पौत्रादयः अपि अपत्यत्वेन व्यवह्रियन्ते, केवलः पुत्र एव अपत्यपदवाच्यः इति नास्ति। समीचीनम्। अतः अत्र इदम् अवधानं कर्तव्यम्। अत्र च कश्चन विशेषः मया वक्तुम् इष्यते। पुत्रादयः अथवा पौत्रादयः नरकात् पितामहादीनाम् अथवा पितॄणाम् उद्धर्तारः कुतः भवन्ति इति चेत् तत्र पौराणिकलोके तु तावत् नरकविशेषः एकः कल्प्यते। दुष्टानि कर्माणि कुर्मः यदि, तर्हि तत्र नरकलोकः एकः वर्तते, तस्मिन् लोके जनाः पतन्ति। वस्तुतः सः लोकः अत्रैव अस्ति, भुवि एव अस्ति। यदा कश्चन जनः अथवा अस्माकं पितामहादयः अस्माकं दुष्टव्यवहारकारणात् तेषां वृद्धावस्थायां वार्धक्ये यदा तेषाम् असामर्थ्यं भवति, तदा ते यदा कष्टम् अनुभवन्ति, सति पुत्रे अथवा सति पौत्रे अपि ते स्वकीयस्य जीवनस्य तत्र तादृश अवस्थायां यादृश अवस्थायां तेभ्यः कस्यचित् आलम्बनस्य अपेक्षा भवति, सेवायाः अपेक्षा भवति, तेषां सर्वविधस्य अपि कार्यस्य सौकर्याय कश्चन सहायकत्वेन कश्चन अपेक्षितः भवति। तत्समये ते यदि कञ्चन तादृशं न प्राप्नुवन्ति, तर्हि तेषां तादृशी अवस्था एव नरकावस्था वर्तते। अतः तादृशनरकात् ये पुत्रादयः अथवा पौत्रादयः तान् उद्धरन्ति, नाम निष्कासयन्ति। कथं निष्कासयन्ति? नाम तेषां सेवां कुर्वन्ति, समये तेभ्यः अपेक्षितान् पदार्थान् यच्छन्ति, तेषाम् अनुकूले वातावरणे वासः भवतु इति यत्नं कुर्वन्ति, तेषाम् अनारोग्ये वा अथवा आरोग्ये वा सर्वविधायामपि अवस्थायां तान् पश्यन्ति। इति कारणात् ते पौत्रादयः अथवा पुत्रादयः उद्धर्तारो भवन्ति इति तत्र अभिप्रायः एषः। समीचीनम्। अतः तत्तु पौत्रादयः अपि कर्तुं शक्नुवन्ति, केवलस्य पुत्रस्य एव तद्दायित्वं भवति इति तु नास्ति खलु। यतः पितामहात् अस्मत्पिता सञ्जातः, अस्मत्पितुः सकाशात् वयं सञ्जाताः। अतः सर्वेपि अस्माकम् आदरभाज एव भवन्ति इति कृत्वा सर्वेष्वपि तत्र अस्माकम् एषा दृष्टिः भवत्येव। अतः एतया व्युत्पत्त्या तत्र भाष्यकारेण प्रतिपादितं पौत्रादीनामपि अपत्यत्वम् अस्त्येव भोः इति। अग्रे उच्यते एतच्च महाभारतादौ, नाम महाभारतादिग्रन्थेषु जरत्कार्वाद्युपाख्यानेषु प्रसिद्धमेव इति। तत्र जरत्कारुः
जरत्कारोः तत्र जरत्कारवादीनाम् उपाख्यानं किञ्चन आयाति महाभारतग्रन्थे अथवा अन्येषु अपि पुराणादिषु ग्रन्थेषु। तत्र इदं प्रसिद्धं वर्तते। नाम कथं पुत्रादयः पौत्रादयश्च नरकात् उद्धर्तारः भवन्ति इति। तदर्थं भारतग्रन्थे अर्थात् महाभारतग्रन्थे जरत्कारवाद्युपाख्यानं तत् उपाख्यानानि अस्माभिः अवश्यं तत्र पठनीयानि। इतिहासोऽपि नूनमेव ज्ञातव्यः। अग्रे कथयति, कोशस्तु सूत्रभाष्यादिविरुद्धत्वात् उपेक्ष्य एव। पूर्वं कोशस्य उदाहरणं दत्तं खलु, प्रायः अमरकोशः एव स्यात्, द्रष्टव्यं। कोशमुद्घाट्य पश्यन्तु। किं नाम आत्मजस्तनयः सूनुः सुतः पुत्रस्त्रियां त्वमी आहुर्दुहितरं सर्वे पत्यन्तो कन्दयोः समे इत्यादि। तत्र इत्यादि निर्णयपूर्वकं कोशकारः यद्दार्ढ्येन वदन् अस्ति, ऋषीणाम् अभिप्रायम् अनवगत्य केवलस्य पुत्रस्य कृते एव अपत्यम् इति कथयन् अस्ति, सः कोशः अथवा सः कोशकारस्तु उपेक्ष्यः एव। तर्हि एतेन ज्ञायते यत् सर्वविधम् अपि ज्ञानं कोशेन न लभ्यते। तत्र अवधानं कर्तव्यं। सर्वविधं ज्ञानं नाम शब्दस्य अर्थपरकं ज्ञानं यद् वर्तते तत् सर्वात्मना कोशान्न लभ्यते। कोशादपि अतिरिक्ता काचित् ऋषिपरम्परा अस्माभिः शब्दानां ज्ञानाय आश्रयणीया भवत्येव। एवं खलु। वस्तुतस्तु अमरकोशस्य विषये तु प्रसिद्धिरपि अस्ति एव खलु। अमरकोशः पापीयान् सर्वं भाष्यमचूचुरुत् इति। नाम समग्रस्य अपि भाष्यस्य चौर्यं कृतवान् सः। नाम इति विद्वांसः वदन्ति। नाम तत् व्यङ्ग्यशैल्या उच्यते, यद्यपि तथा तस्मिन् आदरः एव सर्वेषां वर्तते। नाम अमरकोशकारेण यद्यदुक्तं तत् सर्वं तेन भाष्यादेव उद्धृतं। महाभाष्यग्रन्थादेव सिद्धान्तपूर्वकं शब्दानाम् अर्थाः एवमेव रीत्या ततः एव ते स्वीकृताः। केवलं श्लोकबद्धरूपेण शब्दानां प्रकरणशः सङ्कलनं कृतं, नूतनं कार्यं तु किमपि न कृतं, सर्वं भाष्यादेव स्वीकृतं वर्तते। परन्तु मानवाः खलु वयम्, अतः कदाचित् भाष्यादीनाम् अथवा ऋषीणां स्वारस्यं पूर्णतया नापि अवगन्तुं शक्नुमः इति कृत्वा यदि कोशकारस्य काचित् तादृशी न्यूनता अत्र अस्ति तर्हि सा अस्माभिः पूर्णतां प्रति नेया, अथवा पुत्रः एव अपत्यम् इति सिद्धान्तः तु तत्र अस्माभिः किञ्चित् उपेक्षणीयः। नाम तत्रैव बुद्धिः, उपेक्षा नाम अनादरः इति भावः न, तत्रैव बुद्धिः कर्तव्या इति न। ततः ऊर्ध्वं ऋषीणामपि अभिप्रायः कश्चन तत्र अस्माभिः ज्ञातव्यः इति। समीचीनम्। अतः सम्यक्तया अत्रैव स्पष्टीकर्तव्यम् अपत्यन्नाम किम्। अत एव तत्र यदुक्तं किम् अपत्यं पौत्रप्रभृतिगोत्रम् इति। तत्र तस्य गोत्रसंज्ञा अपि सिद्ध्यति। नाम नाम पुत्रस्य यः पुत्रः, पौत्रादयः ये वर्तन्ते तेषां गोत्रसंज्ञा भवति इति अस्माकं स्पष्टता जायते। सूत्रस्य अग्रे इतोपि स्पष्टतां विदधानः कथयति व्याख्याता, कञ्चन विषयं कथयति। न चैवमपि गर्गस्य पुत्रः अपि अंगिरसः पौत्रत्वात् गोत्रं स्यादिति वाच्यं। यस्य यः पौत्रादिः तस्य तद्गोत्रमिति व्याख्यानात् इत्यलं। नाम अस्मिन् एतत् सूत्रविषये अन्तिमाम् एकां स्पष्टतां कुर्वन् व्याख्याता अत्रैव उपसंहरन् अस्ति। पश्यन्तु, पङ्क्तेः समन्वयनम् एवं कर्तव्यम्। गर्गस्य पुत्रः कश्चन वर्तते, गार्ग्यः वा अथवा यः कोऽपि। गर्गस्य पिता कः इति चेत् अंगिराः अंगिर ऋषिः गर्गस्य पिता वर्तते। समीचीनम्। अंगिरसः पुत्रः कः? गर्गः वर्तते। तर्हि गर्गस्य यः पुत्रः अस्ति सः कस्य पौत्रः वर्तते? अंगिरसः पौत्रः वर्तते।
समीचीनं। तर्हि अङ्गिरसः पौत्रः यः वर्तते सः अङ्गिरसः कृते एव गोत्रसंज्ञकः भवति, अथवा अङ्गिरसः पौत्रत्वेन एव तस्य गोत्रसंज्ञा भवति। अर्थात् इतोपि सरलतया यदि कथयामः, यदि अङ्गिरसः आरभ्य वयं वंशपरिगणनां कुर्मः तर्हि अङ्गिरसः पुत्रः यः गर्गः तस्य यः पुत्रः सः संज्ञां भजते। परन्तु यदि वयम् अङ्गिरसः पुत्रः यः वर्तते गर्गः ततः आरभ्य गणनां यदि कुर्मः तर्हि गर्गस्य पुत्रः गोत्रसंज्ञकः न भवितुमर्हति, एवं खलु? आम्, गर्गस्य पुत्रः अस्ति एषः अङ्गिरसः पौत्रः अस्ति अतः गोत्रसंज्ञकः न, तथा न। अस्माभिः साक्षात् गर्गस्य पुत्रः गोत्रसंज्ञकः अस्ति इति वक्तुं न शक्यते। अस्माभिः यदि गर्गस्य पुत्रस्य गोत्रसंज्ञा सम्पादनीया तर्हि अङ्गिरसः पुत्रस्य पुत्रः एषः अर्थात् अङ्गिरसः पौत्रः गोत्रसंज्ञकः भवति इत्येव वक्तव्यम्। इतोपि सरलतया कथयामि, यदि पुत्रः गोत्रसंज्ञकः न भवति, स्यात् नाम सः कस्यापि पौत्रः, परन्तु गोत्रसंज्ञकस्तु पौत्रः एव वक्तव्यः, पुत्रः गोत्रसंज्ञकः न वक्तव्यः इति अभिप्रायः, एवं खलु? कथयति यस्य यः पौत्रादिः, तदेव अग्रे वाक्यस्य उत्तरभागेन एषा स्पष्टता जायते। यस्य यः पौत्रादिः तस्य तद्गोत्रं, तस्य नाम यस्य यः पौत्रः भवति तस्य पौत्रस्य एव गोत्रसंज्ञा भवति। अस्य पुत्रः अस्ति, सः कस्यचित् पौत्रः अस्ति, परन्तु अस्य पुत्रः सन् सः गोत्रसंज्ञां न प्राप्नोति, सः तु कस्यचित् पौत्रः सन्नेव गोत्रसंज्ञां प्राप्नोति इति पङ्क्तेः आशयः। समीचीनम् इति तत्र अपत्यं पौत्रप्रभृतिगोत्रम् इत्यस्य सूत्रस्य अर्थः भवति। गार्ग्यः, वात्स्यः इत्यादीनि उदाहरणानि अस्माभिः अत्र द्रष्टुं शक्यन्ते। पूर्वम् उदाहरणानि साधितानि अपि सन्ति, अग्रे उदाहरणानि साधयिष्यन्ते अपि। समीचीनम्। एवञ्च अस्माभिः गोत्रसंज्ञाविषये चिन्तनं कृतं। गोत्रं कश्चन अपत्यस्य एव प्रकारः अस्ति इत्यपि अस्माभिः ज्ञातं, परन्तु पौत्रादयः सन्ति ये अपत्यभूताः तेषामेव गोत्रसंज्ञा। पुत्रत्वेन गृह्यते यदपत्यं तस्य गोत्रसंज्ञा तु न इति अवधानं कर्तव्यम्। समीचीनम्। इदानीम् अस्माभिः अग्रे तत्र युवसंज्ञाविषये सूत्रं पठनीयं वर्तते। तत्र सूत्रम् एवं भवति, जीवति तु वंशे युवा इति। साक्षात् अग्रिममेव सूत्रं भवति अष्टाध्याय्याम् अपि। तस्य सूत्रस्य सर्वादौ अस्माभिः पदच्छेदः, पदपरिचयः, पदच्छेदादिकञ्च सर्वं ज्ञातव्यम्। समीचीनं। तत्र प्रथमं पदं जीवति इति भवति। जीवप्राणधारणे इति धातोः शत्रुप्रत्ययान्तः शब्दः भवति जीवत् इति। तस्य सप्तमी विभक्तेः एकवचनं भवति जीवति इति पुंलिङ्गे। नपुंसकलिङ्गे अपि जीवति इति भवितुम् अर्हति, स्त्रीलिङ्गे तु जीवत्याम् इति भवति। यतः उगितत्वात् ङीपि सति जीवती इति तत्र शब्दः सम्पन्नः भवति। तदनन्तरं द्वितीयं पदं वर्तते तु इति। तु इति अवधारणे प्रयुज्यमानं किञ्चन अव्ययं वर्तते। अन्वयक्रमे क्व एषा इदं तु इति अव्ययं प्रयोक्तव्यं तद् ज्ञास्यते अग्रे।
ततः परम् अग्रिमं पदं वर्तते वंश्ये इति। वंश्ये इति सप्तमी विभक्तेः एकवचनं भवति। अस्यापि व्युत्पत्तिप्रकारः अथवा विशिष्टः अर्थः अग्रे वक्ष्यते। ततः परम् अग्रिमं पदं भवति युवा इति। युवा इति युवन् इत्यस्य शब्दस्य तत्र प्रथमाविभक्तेः एकवचनान्तं पदं भवति। समीचीनं। गतसूत्रम् अस्ति खलु साक्षात् अपत्यं पौत्रप्रभृतिगोत्रं, तस्मात् सूत्रात् अत्र अपत्यं पौत्रप्रभृति इति अनुवर्तते। समीचीनम्। इदानीं व्याख्यानं प्रविशामः। व्याख्याता किं कथयति तत् पश्यामः। आदौ वंश्ये इति पदं खलु प्रयुक्तं। किं नाम वंश्यम् अथवा कः नाम वंश्यः तद्विषये कथयति। आदौ वंशः नाम कः तस्य परिभाषां कथयति। वंशः उत्पादकपित्रादिपरम्परा इत्युच्यते। नाम उत्पादकाः सन्ति ये पित्रादयः, तेषां परम्परा। नाम मम उत्पादकः मम पिता, तस्य उत्पादकः तस्य पितामहः, तस्य उत्पादकः तस्यापि पिता, क्षन्तव्यः, मम उत्पादकः पिता, तस्य उत्पादकः तस्य पिता, एवं तस्य पिता, एवं तस्य पिता, एवं तस्य पिता। अतः एतादृशी उत्पादकपित्रादिपरम्परा या वर्तते, सा उत्पादकपित्रादिपरम्परा वंशः इत्युच्यते। समीचीनं। तत्र भवः वंश्यः। तत्र भवः इत्यस्मिन् अर्थे तत्र एकं सूत्रमस्ति दिगादिभ्यो यत्, तेन सूत्रेण तदेव कथयन् अस्ति अग्रे व्याख्याता। दिगादित्वाद्यत् नाम दिगादिभ्यो यत् इत्यनेन सूत्रेण यत् इति प्रत्ययः भवति। कस्मात् शब्दात्? वंश इत्यस्मात् शब्दात्। अतः वंश य, तत्र शकारोत्तरवर्ती यः अकारः तस्य लोपः भवति। वंश य, वंश्य इति रूपं तत्र सिद्ध्यति। सुप्रत्ययः समायाति, तस्य ऋत्वविसर्गादिकं कृत्वा वंश्यः इति प्रयोगः सिद्धः भवति। समीचीनं। तदाह किमाह वंशे पित्रादौ जीवति इति। नाम सूत्रार्थं पश्यन्तु। वंशे पित्रादौ जीवति अग्रे कथयति। सूत्रार्थस्य एतावन्तं भागमेव उक्त्वा व्याख्याता कथयति जीवति इति सप्तम्यन्तम् इति। जीवति तत् कथं सप्तम्यन्तं भवति इति पदपरिचयवेलायाम् उक्तमेव। अतः वंशे पित्रादौ जीवति पौत्रादेः यदपत्यं। नाम पौत्रादेः इति सूत्रार्थः कुतः आयातः तत् कथयति अग्रे। पूर्वसूत्रात् पौत्रप्रभृति इत्यनुवृत्तं षष्ठ्या विपरिणम्यते इति भावः। नाम तस्य षष्ठ्या विपरिणामो भवति इत्यर्थः। नाम तत्र पौत्रप्रभृति इति वर्तते, अत्र पौत्रादेः इति तस्य षष्ठीविभक्त्यन्ततया अनुवर्तनं भवति इत्यर्थः। अग्रे उच्यते यदपत्यं। मूले उक्तं खलु यद अपत्यं चतुर्थादि। तद् युवसंज्ञम् एव न तु गोत्रसंज्ञम् इति। समीचीनम्। एवं खलु यदपत्यम् इत्यत्रापि कथयति व्याख्याता तस्यापत्यम् इत्यतस्तदनुवृत्तेरिति भावः। आम्, तस्यापत्यम् इत्यतः अपत्यमिति अनुवर्तते। गतसूत्रे अपत्यग्रहणस्य तु अन्यत् प्रयोजनम् अस्माभिः दृष्टमेव। अस्तु, अग्रे कथयति तुरवधारणे युवा इत्यनन्तरं द्रष्टव्यः इति। नाम मूले युवा इति उक्तं खलु, तदनन्तरं तु इति यः अवधारणार्थे प्रयुक्तः शब्दः अथवा अवधारणार्थे इदम् अव्ययं यत् प्रयुक्तं तद् तत्र युवन् इति शब्दानन्तरं नाम मूले यद् नाम सूत्रे यद् युवा इति पदं प्रयुक्तं तदनन्तरं तु इति अव्ययम् अन्वयसौकर्यं पुरस्कृत्य तत्रैव प्रयोक्तव्यम् इत्यर्थः।
तदाह किमाह युवसंज्ञम् एव इति नाम युवसंज्ञम् एव भवति। पुनः इदानीं सूत्रार्थं पश्यन्तु। वंशे पित्रादौ जीवति इति नाम पित्रादयः यदा तत्र जीवन्तः भवन्ति, नाम तेन दिवङ्गताः भवन्ति, जीवावस्थायामेव यदा भवन्ति तदा पौत्रादेः यद् अपत्यं, नाम अहमस्मि, मम पुत्रः अस्ति, तस्यापि यः पुत्रः वर्तते, नाम मम पौत्रः यः वर्तते, तस्य पौत्रस्यापि यद् अपत्यं भवति, नाम चतुर्थे स्थाने यत् तिष्ठति तत्र अवधानं कर्तव्यं। प्रथमं स्थानं मम, द्वितीयं स्थानं मम पुत्रस्य, तृतीयं स्थानं मम पौत्रस्य, तस्यापि तत्र अपत्यानि यानि सन्ति, चतुर्थादि यद्भवति, नाम चतुर्थस्थानादारभ्य यानि अपत्यानि भवन्ति तेषां का संज्ञा भवति? युवसंज्ञा कथयति। युवसंज्ञमेव तद् पौत्रादेः यद् अपत्यं, नाम चतुर्थस्थाने यद् अपत्यं वर्तते तद् युवसंज्ञम् एव भवति, न तु गोत्रसंज्ञं। तेषां गोत्रसंज्ञा तु न भवति इति तत्र उच्यते। समीचीनं। गोत्रसंज्ञा तु पौत्रादि तत्र अपत्यत्वेन विवक्षितं यत् पौत्रादीनामेव गोत्रसंज्ञा, तेषामपि अग्रे यानि अपत्यानि वर्तन्ते तेषां तु गोत्रसंज्ञा न, तेषां तु युवसंज्ञा भवति इति। समीचीनम् इति सूत्रार्थः। अग्रे कथयति, नाम युवसंज्ञम् एव इति तत्र एवकारः कुतः उच्यमानः वर्तते इति चेत् तत् कथयति। तेन नाम एवं रीत्या व्याख्यानेन अथवा एतत् सूत्रारम्भद्वारा एकसंज्ञाधिकारबहिर्भावे अपि, नाम एकसंज्ञायाम् अस्य अन्तर्भावो न भवति। कस्य अन्तर्भावः? तन्नाम तत्र एकसंज्ञाधिकारः क्व भवति इति चेत् प्रथमाध्याये खलु भवति आकडारादेका संज्ञा, तद्विषये अस्माभिः शब्दाधिकारप्रकरणे विस्तरेण पठितं। नाम कडाराः कर्मधारये इत्यतः पूर्वम् आकडारादेका संज्ञा इत्यतः च अनन्तरं क्वचित् संज्ञाद्वयं यदि प्राप्तं भवति तर्हि एका एव संज्ञा भवति। का? या परा भवति, या च अनवकाशा भवति, यस्याः क्वचित् अवकाशो न भवति, तादृशी परत्वेन विद्यमाना संज्ञा एव तत्र भवति। अन्या या संज्ञा भवति, पूर्वसंज्ञा या भवति, तस्यास्तु निवृत्तिः भवति इति। परन्तु कथयति तेन एकसंज्ञाधिकारबहिर्भावेपि, नाम एकसंज्ञाधिकारे एषा व्यवस्था नास्ति। का व्यवस्था? गोत्रसंज्ञा अपि च युवसंज्ञा, एवं खलु। ततः बहिः एषा संज्ञा वर्तते, वा न वा? अतः प्रकृते तु संज्ञाद्वयमपि यदि क्वचित् प्राप्तं तर्हि तत्र युवसंज्ञा एव भवति इति, गोत्रसंज्ञा न भवति इति। तदेव कथयन्नस्ति एकसंज्ञाधिकारात् बहिर्भावे, नाम इमानि सूत्राणि कानि? अपत्यं पौत्रप्रभृतिगोत्रं ततः जीवति तु वंशे युवा इति। समीचीनम्। अतः तत्र गोत्रसंज्ञायाः अपि अस्मिन् न समावेशः इति भावः। नाम गोत्रसंज्ञायाः समावेशः अत्र न भवति। वस्तुतः किमुक्तम्? अपत्यं पौत्रप्रभृतिगोत्रमिति उक्तं खलु। नाम पौत्रादयः, नाम पुत्रादारभ्य अग्रे याः सन्ततयः वर्तन्ते तासां गोत्रसंज्ञा भवति इत्युक्तं। समीचीनं। तर्हि इदानीं येषाम् अस्माभिः युवसंज्ञा अधुना उच्यमाना वर्तते ते पौत्रादिष्वपि अन्तर्भवन्त्येव खलु। चतुर्थस्थाने ये वर्तन्ते तेषां पौत्रादिषु, नाम पौत्राणाम् अपत्यानि तानि खलु, प्रपौत्रादिषु तेषाम् अन्तर्भावः भवति। पौत्रादि इत्यत्र पौत्रप्रभृति इत्यत्र प्रभृतीति गणनसामर्थ्यात् पौत्राणामपि अपत्यानि, तेषामपि अपत्यानि यदि सः जीवावस्थायाम् अस्ति तर्हि तेषामपि गोत्रसंज्ञा प्राप्ता खलु। यतः
पौत्रादिषु प्रपौत्रादयः अपि अन्तर्भवन्त्येव खलु, वा न वा? परन्तु एतत् सूत्रारम्भसामर्थ्यात् तु पौत्रादेः यानि अपत्यानि सन्ति तेषां तु गोत्रसंज्ञा न भवतु, युवसंज्ञा एव भवतु, युवापत्यसंज्ञा एव भवतु। एतदर्थं तत्र इदं सूत्रम् आरब्धं वर्तते इति। नाम एतादृशम् अवधारणं तत्र क्रियते। तत्र गोत्रसंज्ञायाः अपि प्राप्तिः भवति। नाम प्रपौत्रादयः अपि संज्ञकाः प्राप्यमाणाः आसन्। केन? अपत्यं पौत्रप्रभृतिगोत्रम् इत्यनेन सूत्रेण। परन्तु एतत् सूत्रारम्भात् तु तत्र चतुर्थस्थाने, नाम पौत्राणामपि अपत्यानि यानि वर्तन्ते तेषां तु तत्र युवसंज्ञा एव भवति, तत्र गोत्रसंज्ञा न भवति। स्यात् नाम एतत् संज्ञाद्वयम् एकसंज्ञाधिकारात् बहिर्भूतम्। यदि तु एकसंज्ञाधिकारे एतत् सूत्रद्वयम् अभविष्यत् तर्हि तु अपरस्य निवृत्तिः, नाम पूर्वं गोत्रसंज्ञायाः निवृत्तिः भवति स्म, युवसंज्ञायाः प्रवृत्तिः भवति स्म। परन्तु अत्र किमुक्तं? नाम युवसंज्ञम् एव इति उक्तं विशेषेण तत्र, न तु गोत्रसंज्ञं। तादृशं निर्धारणं, तादृशम् अवधारणं तत्र तु इति ग्रहणं कृतं खलु सूत्रे, तत्तु ग्रहणात् आयाति इत्यर्थः। अतः तत्र एकसंज्ञाधिकारे असत्वे अपि प्रकृते युवसंज्ञा या भवति सा संज्ञा गोत्रसंज्ञां प्रबाध्य प्रवर्तते प्रकृतस्थले। नाम प्रकृते गोत्रसंज्ञा चतुर्थादिपौत्राणाम् अपत्यादिषु, नाम पौत्राणां चतुर्थस्थाने, नाम कस्यचित् कृते चतुर्थे स्थाने, नाम पौत्रस्य अपत्यानि यानि वर्तन्ते तेषामपि गोत्रसंज्ञा यथा न स्यात् तदर्थं प्रकृते अवधारणार्थं तु ग्रहणं सूत्रे कृतं वर्तते इति भावः। समीचीनम्। अतः पौत्रादीनाम् एव तत्र गोत्रसंज्ञा, पौत्रादीनां यानि अपत्यानि वर्तन्ते तेषां तु गोत्रसंज्ञा न, तेषां तु युवसंज्ञा एव भवति इत्यर्थः। समीचीनम्। तदेव च मूले उक्तं, न तु गोत्रसंज्ञं, परन्तु एतेषां गोत्रसंज्ञा तु न भवति इत्यर्थः। समीचीनम्। अग्रे कश्चन विशेषः अत्र उच्यमानः वर्तते। नाम अग्रे यः विचारः इदानीं करिष्यते तत्र एषः विषयः इतोपि अस्माकं बुद्धौ दार्ढ्येन स्थापयिष्यते ग्रन्थकारेण, यत् युवसंज्ञा येषाम् उच्यमाना वर्तते तेषां गोत्रसंज्ञा अपि यदि स्यात् तर्हि का अनिष्टता स्यात् तद् एकेन निदर्शनेन अथवा उदाहरणमुखेन अस्माकं कृते व्याख्याता इदानीं बोधयन्नस्ति। कथयति, युवसंज्ञया सह गोत्रसंज्ञायाः समावेशे तु, नाम येषां युवसंज्ञा जाता वर्तते तेषां गोत्रसंज्ञा अपि भवतु इति एतादृशे समावेशे तु शालङ्काः इति पैलीयाः इति च न स्यात्। प्रयोगः साधनीयः अस्ति। कः? शालङ्काः, अपि च कः? पैलीयाः इति। नाम एतत् प्रयोगद्वयं न सिद्ध्येत् यदि युवसंज्ञया सह गोत्रसंज्ञायाः अपि समावेशः स्यात् इति। तर्हि कथं शालङ्काः इति प्रयोगः न स्यात् अथवा पैलीयाः इति प्रयोगः न स्यात् तद्विषये अग्रे कथयन् अस्ति। कथयति, शलङ्कुः कश्चन वर्तते, तस्य नाम वर्तते शलङ्कुः, तस्य गोत्रापत्यं शालङ्किः। समीचीनं। गोत्रञ्च किं भवति जानन्ति खलु? अपत्यं पौत्रप्रभृतिगोत्रम् अधुनैव अस्माभिः पठितं। कथयति, नाम तत्र तदेव शलङ्कु इति शब्दात् इञ इति प्रत्ययः भवति। कथयति, पैलादिगणे शालङ्की इति पाठात् प्रकृतेः शलङ्कादेशश्च
नाम इयप्रत्ययः तु इयप्रत्ययः अपत्यार्थे भवत्येव, परन्तु प्रकृते तत्र पैलादिगणे शालङ्किशब्दः पठितः इति कृत्वा तत्र प्रकृतेः शलङ्कादेशः भवति। वस्तुतः प्रकृतिः का शलङ्कु, परन्तु तस्याः स्थाने अकारान्तादेशः शलङ्क इति आदेशोऽपि भवति इत्यर्थः। समीचीनम्। पैलादिगणश्च अस्माभिः पठितः एव, यतः पैलादिभ्यश्च इति सूत्रं वयं पठितवन्तः एव स्मः। तेन तदेव युवापत्यस्य प्रत्ययस्य लुग् विधीयते इति अस्माभिः दृष्टमेव आसीत्। अतः पैलादिभ्यश्च इति सूत्रमपि वयं जानीमः। अस्तु, कथयति शलङ्कुः नाम कश्चित्, पुनः पश्यन्तु व्युत्पत्तिं। तस्य गोत्रापत्यं शालङ्किः भवति, तत्र इञ प्रत्ययः भवति। समीचीनम्। इञ प्रत्ययस्तु अत्र बाह्वादिगणपाठसामर्थ्यात् कर्तव्यः इति भाति। यतः अत इञ इत्यनेन अपि वक्तुं शक्यते, यदि तत्र पैलादिगणे शालङ्की इति पाठात् प्रकृतेः शलङ्कादेशं यदि कुर्मः, प्रकृतेः शलङ्कादेशः यदि कृतः, तर्हि शलङ्कादेशानन्तरम् अदन्तत्वं सम्पद्यते। अदन्तत्वात् परम् अत इञ इत्यनेन इञ इति तत्र प्रत्ययः कर्तव्यः। अथवा बाह्वादिगणे अपि तत्र पठितेभ्यः शब्देभ्यः इञ इति प्रत्ययः विधीयते, परन्तु बाह्वादिगणे शलङ्कुशब्दः शालङ्किशब्दः अस्ति वा इति द्रष्टव्यं। यद्यपि न स्यादेव, अतः एव प्रकृते पैलादिगणे पाठात् तस्य शलङ्कादेशः निपात्यते शलङ्कु इति शब्दस्य। ततः परम् अदन्तत्वं सम्पाद्य अत्र इञ प्रत्ययः वक्तव्यः इति मम भाति। अस्तु, भवतु नाम। तर्हि अस्माभिः अत्र किं कृतं, शलङ्कुशब्दः वर्तते, शलङ्कुशब्दस्य शलङ्कादेशः एवं खलु, ततः इञ प्रत्ययः। समीचीनं। तत्र कथयति, तर्हि का स्थितिः जाता, शलङ्क इञ, आदिवृद्धिः शालङ्क इञ, इञः इ अवशिष्यते, यस्येति च इत्यनेन शालङ्क इत्यत्र ककारोत्तरवर्ती यः अकारः, तस्य अकारस्य लुक् सत्यं लोपः भवति। शालङ्क इ शालङ्की इति। तर्हि शलङ्कोः गोत्रापत्यं कः भवति, शालङ्किः इति भवति। समीचीनम्। अग्रे कथयति, शालङ्केः अपत्यं युवा अपि शालङ्किरेव। समीचीनं। शालङ्किः साधितं, शालङ्किः कस्य अपत्यं वर्तते, कस्य गोत्रापत्यं वर्तते, गोत्रापत्यं नाम पौत्रादिः इति, कस्य शलङ्कोः, एवं खलु। तर्हि शलङ्कोः अपत्यं कः स्यात् इत्यपि जिज्ञासा जायते खलु। शलङ्कोः अपत्यं शालङ्कवः इति स्यात्, अण इति प्रत्ययं यदि कुर्मः तर्हि, यथा औपगवः इति साधितम्। अस्तु, विशेषः यदि कश्चन स्यात् तर्हि तत्तु अग्रे ज्ञास्यते, सद्यः एवं चिन्तयन्तु। तर्हि शलङ्कोः गोत्रापत्यं शालङ्किः। कथयति, शालङ्केः अपत्यं युवा अपि शालङ्किरेव। कुतः कथयति, तत्र युवापत्यार्थे ञञोश्च इत्यनेन फक् प्रत्ययः क्रियते। एषः विषयः पूर्वमपि पठितः वर्तते, उदाहरणान्तरे पठितः, परन्तु पठितः वर्तते। नाम उदाहरणान्तरसाधनाय पठितः, परन्तु अयं विषयः पूर्वं पठितः अस्ति, एवं खलु। तर्हि किं कथयति, ञञोश्च इति फक् कस्मिन् अर्थे, शालङ्केः युवापत्यार्थे। समीचीनं। कथयति, पैलादिभ्यश्च इति तस्य लुक्, पैलादिभ्यश्च इत्यनेन सूत्रेण तस्य लुक् भवति। तर्हि किम् अवशिष्यते, शालङ्की इत्येव अवशिष्यते। अतः शालङ्केः युवापत्यं शालङ्किः, गोत्रापत्यं तु गोत्रापत्यमपि शालङ्किरेव आसीत्। अतः गोत्रापत्यमपि शालङ्किः, युवापत्यमपि शालङ्किरेव भवति इति। समीचीनम्। इदानीं चतुर्थे स्थाने तत्र अग्रे उच्यते किं, शालङ्केः यूनश्छात्राः इत्यर्थे प्रथमं स्थानं कस्य, शलङ्कोः, द्वितीयं स्थानं कस्य, तस्य पुत्रस्य, एवं खलु। तृतीयं स्थानं तस्य युवापत्यस्य, चतुर्थं स्थानं इदानीम् अग्रे आगच्छद्वर्तते
शालङ्केः यूनश्छात्राः इति कथयति। इदानीं शालङ्किः यः वर्तते तस्य छात्राः ये वर्तन्ते इत्यर्थे, नाम अस्मिन् अर्थे यूनः छात्राः नाम युवसंज्ञकाः सन्ति ये चतुर्थक्रमे तिष्ठन्ति ते इयश्च इत्यणि नाम इयन्तात् अण भवति। शालङ्काः इति रूपं समीचीनं। शालङ्की अण आदिवृद्धिः भवति पर्जन्यलक्षणप्रवृत्या, नाम आदौ एव आदि तत्र वृद्धिवर्णः एव अस्ति। शालङ्की भत्वात् इकारलोपः, शालङ्क शालङ्का सु जस् प्रत्ययः बहुवचने पूर्वसवर्णदीर्घे सति सस्य ऋत्वविसर्गे च सति शालङ्काः इति रूपं सिद्ध्यति। एवमेव इदानीम् अन्यद्रूपं पैलीयाः इति साधनीयं। समीचीनम्। आदौ अनयोः रूपसिद्धिः खलु ज्ञातव्या, तदनन्तरम् अस्माभिः यः सिद्धान्तः आपत्तिः च आरब्धः वर्तते तस्याः स्पष्टता भविष्यति। एवं खलु। तर्हि कथयति पैलीयाः इत्यस्यापि रूपसिद्धिं कथयति। तथा नाम यथा पूर्वं, तथा यथा गतम् उदाहरणं साधितं तद्वद् इदमपि तथा पीलायाः गोत्रापत्यं पैलः इति। समीचीनं। पीलाया वा इति अण समीचीनं। पैलस्य युवापि पैलः एव पूर्वं पठितम् अस्ति अस्माभिः। कुतः अणोद्व्यचः इति फिञ् नाम युवापत्यार्थे फिञ् प्रत्ययः भवति, परन्तु तस्य पैलादिभ्यश्च इत्यनेन लुक् भवति। पैलशब्दस्य प्रथमः एव शब्दः वर्तते पैल इति। पैलगणे विद्यमानेषु शब्देषु प्रथमः एव शब्दः पैल इति। अतः पैलस्य युवापत्यमपि पैलः एव भवति। अग्रे पैलस्य यूनश्छात्राः इति नाम प्रत्ययाः युवसंज्ञकाः ये छात्राः वर्तन्ते अग्रे, नाम पैलस्यापि ये छात्राः वर्तन्ते नाम ततोपि अग्रिमक्रमे ये तिष्ठन्ति छात्राः इत्यर्थे वृद्धाच्छः नाम वृद्धसंज्ञकत्वात् छ प्रत्ययः भवति। समीचीनं। यन् छात्राः अपि यूनः भवन्ति वा इति भवतां यदि जिज्ञासा वर्तते तस्याः जिज्ञासायाः अपि उत्तरोत्तरं स्पष्टता भविष्यति। सद्यः तेपि यूनः एव वर्तन्ते नाम युवसंज्ञकाः एव वर्तन्ते। कुतः चतुर्थे स्थाने आगत्य उपविष्टाः सन्ति, अतः ततोपि अग्रे आगत्य ते स्थिताः वर्तन्ते इति खलु। यतः पितृपितामहादीनां यथा वंशः भवति तद्वद् अस्माकम् आचार्याणां गुरूणामपि कश्चन वंशः विद्यावंशः अपि भवति इति च अस्माभिः संख्यावंशेन इति सूत्रसन्दर्भे अपि पठितम् अस्ति। अतः अत्र छात्राणां पैलस्य छात्राः ये वर्तन्ते तेपि अत्र युवत्वं भजन्ते इत्यर्थः। समीचीनं। विशेषस्तु अग्रे ज्ञास्यते। भवतु। पैलस्य यूनश्छात्राः इत्यर्थे वृद्धाच्छः समीचीनं। पैल छ अग्रे पैलीयाः इति रूपम्। एवं खलु। छस्थाने इयादेशः भत्वात् पैल इत्यत्र लकारोत्तरवर्तीयः अकारः तस्य लोपः पैलीया जसि सस्य ऋत्वविसर्गे सति तत्र पैलीयाः इति रूपं भवति इति तु तत्र शालङ्काः पैलीयाः इत्यनयोः उदाहरणयोः रूपसिद्धिः एतावता उक्ता। समीचीनम्। इदानीम् अग्रे तत्र यदि युवसंज्ञायां गोत्रसंज्ञायाः अपि समावेशः स्यात् तर्हि किं स्यात् तद् अग्रे उच्यते। कथयति युवगोत्रसंज्ञयोः समावेशे तु गोत्रे लुगचि इति फक्फियोरलुक् प्रसज्येत इत्यलम् इति। समीचीनम्। अस्माभिः पैलस्य युवापत्यं पैलः एव भवति, तस्मात् पैल नाम युवापत्यार्थे यः फिञ् प्रत्ययः आगतः तस्य पैलादिभ्यश्च इत्यनेन लुक् कृतः खलु, वा न वा? एवमेव तत्र शालङ्केः अपत्यं युवा अपि शालङ्किरेव भवति। तत्र युवार्थे फक् प्रत्ययः यः आयातः तस्य लुक् खलु कृतः। एवं खलु। केन? पैलादिभ्यश्च इत्यनेन। यदि प्रकृते
गोत्रसंज्ञायाः अपि समावेशः स्यात् तर्हि गोत्रे लुगचि इति प्रवर्तेत। अतः तत्र फक्फ्योः अलुक् प्रसज्येत। तर्हि फकः नाम शालङ्काः इति रूपसाधनाय मध्ये फकः श्रवणं यदि स्यात् तर्हि किं शालङ्काः इति रूपं स्याद् वा? शालङ्कायनः इत्यादि किमपि अनिष्टः प्रयोगः स्यात्। एवमेव पैलशब्दात् अपत्यार्थे तत्र युवापत्यार्थे यः फिञ्प्रत्ययः कृतः तस्य यदि श्रवणं स्यात् तर्हि किं पैलीयाः इति रूपं स्याद् वा? न खलु। पैलायनिः इति किमपि अनिष्टः प्रयोगः स्यात्। अतः सः अनिष्टः प्रयोगः यथा न स्यात् तदर्थं तत्र युवसंज्ञया सह गोत्रसंज्ञायाः समावेशः वारणीयः। स च वार्यते एव। केन? सूत्रकारेण वार्यते एव। कथं वार्यते? तु इति ग्रहणसामर्थ्याद् वार्यते इत्यर्थः। समीचीनम्। अतः एतदर्थमेव तत्र एकसंज्ञा अधिकारे अभावादपि अनयोः द्वयोः सूत्रयोः प्रकृते तु इति अव्ययं यद् अवधारणार्थं प्रयुक्तं तेन तत्र पौत्रादेः यद् अपत्यं चतुर्थादि तद् युवसंज्ञम् एव भवति, न तु गोत्रसंज्ञम् इति अस्माभिः अत्र विशेषेण सूक्ष्मतया इदं ज्ञानम् अयञ्च सिद्धान्तः बुद्धौ स्थापनीयः। अग्रे तद्धितसम्बद्धेषु विचारेषु अस्य अपेक्षा भवति इति एतदर्थम्। समीचीनं भवतु। ततः परम् एतावत्पर्यन्तम् अस्माभिः युवसंज्ञाविधायकम् एकं सूत्रं पठितं वस्तुतः इतः परम् अस्माभिः युवसंज्ञाविधायकम् इतोपि एकं सूत्रं पठनीयं वर्तते। तत् सूत्रं पठित्वा पुनः अस्माभिः युवसंज्ञायाः क्वचित् विकल्पः अपि पठनीयः वर्तते। अतः इतः अग्रिमं यत् सूत्रं तेन सूत्रेण तु तत्र युवसंज्ञा एव विधीयते। तत्र युवसंज्ञार्थं निमित्तानि भिन्नानि भवन्ति। अपि च ततः अग्रिमेण सूत्रेण विकल्पेन युवसंज्ञा विधास्यते। तत्र पक्षे गोत्रसंज्ञा अपि भविष्यति, परन्तु तत्रापि निमित्तानि भिन्नानि भविष्यन्ति। परन्तु अग्रिमस्य सूत्रस्य अवगमनाय, ततोपि अग्रिमस्य सूत्रस्य अवगमनाय एतावत्पर्यन्तं यः विषयः अस्माभिः पठितः सः विषयः सुष्ठुतया तत्र बुद्धौ स्थापनीयः। समीचीनम्। अस्तु। ततः अग्रे किं कथयति? अस्तु, सूत्रमस्ति इत्थं भ्रातरि च ज्यायसि इति युवसंज्ञाविधायकं सूत्रान्तरम् इत्यर्थः। तस्य सूत्रस्य पदच्छेदः द्रष्टव्यः। भ्रातरि इति सप्तमी विभक्तेः एकवचनं भवति। च इति अव्ययपदं भवति। जायसि इति सप्तमी विभक्तेः एकवचनं भवति। वयं जानीमः भ्रातरि इत्यत्र भ्रातृ इति ऋकारान्तशब्दः वर्तते, तस्य सप्तमी विभक्तेः एकवचनम् इदं। च इति अव्ययपदं तु उक्तमेव। जायसि इति ज्यायस् इति शब्दस्य सप्तमी विभक्तेः एकवचनान्तं रूपं भवति। ईयसुन् प्रत्ययान्तः एषः शब्दः वर्तते। तत्र ईयसुन् प्रत्ययः अस्मिन्नेव तद्धितेषु एव अस्माभिः पठिष्यते अग्रे। तत् सम्बद्धं सूत्रं पूर्वमपि तत्तत् स्थाने अस्माभिः श्रुतमेव वर्तते। द्विवचनविभज्योपपदेतरबीयसूनौ इति तेन ईयसुन् प्रत्ययः अत्र उच्यते। अस्तु। तस्य विस्तरेण व्युत्पत्तिः अग्रे पठिष्यते। सद्यः अत्र ज्यायस् इति शब्दः वर्तते। तस्य ज्यायस् इति शब्दस्य सप्तमी विभक्तेः एकवचनं भवति ज्यायसि इति। जीवति तु वंशे युवा इत्यस्मात् सूत्रात् जीवति
युवा इति अनुवर्तते। तस्य अपत्यमित्यतः अपत्यं पौत्रभृतिगोत्रम् इत्यतः पौत्रप्रभृति इति अनुवर्तते। अस्तु, अनुवृत्त्यादिकं सर्वं व्याख्यात्रापि सूक्ष्मतया कथयिष्यते। अनुवृत्तानां पदानां प्रकृते केन सह कथं सम्बन्धः वर्तते इति सर्वमपि अग्रे अस्माभिः द्रक्ष्यते। समीचीनम्। इदानीं तत्र व्याख्यानं प्रविशामः। व्याख्याता किं कथयति इति द्रक्ष्यामः। कथयति जीवतीत्यनुवर्तते, नाम जीवति तु वंशे युवा इति, ततः जीवति इत्यस्य पदस्य अनुवर्तनं भवति इत्यर्थः। तदनन्तरं कथयति तदाह ज्येष्ठे भ्रातरि जीवति। ज्यायसशब्दः ज्येष्ठार्थे उपयुज्यते। तत्र सूत्रार्थं पश्यन्तु। ज्येष्ठे भ्रातरि जीवति कन्याश्चतुर्थादिः युवसंज्ञः स्यात् इति। इदं सूत्रान्तरं भवति। तत्र युवसंज्ञायाः विधानाय अग्रे कथयति अनुजः इत्यर्थः। कन्यान् इत्यस्य अर्थं कथयन् अस्ति कः? व्याख्याता। कन्यान् अर्थात् अनुजः, ज्यायान् अर्थात् ज्येष्ठः, ज्यायान्सौ ज्यायांसः एवं रीत्या पुल्लिङ्गे रूपाणि भवन्ति। ज्यायः ज्यायांसि, ज्यायः ज्यायासि, मनः मनसि मनांसि इति वत् ज्यायः ज्यायसि ज्यायांसि एवं नपुंसकलिङ्गे भवति। ज्यायसि ज्यायस्यौ ज्यायस्यः एवं रीत्या नपुंसकलिङ्गे स्त्रीलिङ्गे च रूपाणि भवन्ति। समीचीनं। तर्हि तत्र उच्यते कन्यान् अर्थात् अनुजः, नाम एतावत् पर्यन्तमेव सूत्रार्थं स्वीकृतवान् व्याख्याता। किं? ज्येष्ठे भ्रातरि जीवति कन्यां, नाम ज्येष्ठः भ्राता यदि जीवावस्थायाम् अस्ति, जीवन् अस्ति, तर्हि यः कन्यान् वर्तते, अनुजः यः वर्तते, समीचीनं। कथयति अग्रे व्याख्यातारं पश्यन्तु। पौत्रप्रभृतीत्यनुवृत्तं षष्ठ्या विपरिणम्यते। अपत्यम् इति अधिकृतं तदुक्तमेव। पौत्रादेः अपत्यम् इत्यर्थः। कथयति नाम पौत्रादेः अपत्यं यद् वर्तते, चतुर्थे स्थाने यद् तत्र भवति, चतुर्थं स्थानं भवति खलु पौत्रादीनाम् अपत्यानाम्, अतः पौत्रादेः अपत्यम् इत्यर्थः। अपत्यम् इति यद् अनुवर्तते तस्य फलितमाः चतुर्थादि इति एवं खलु, नाम चतुर्थादि युवसंज्ञं स्यात्। सूत्रार्थः कथमुक्तः? ज्येष्ठे भ्रातरि जीवति कन्यान्, नाम ज्येष्ठे भ्रातरि जीवति कन्यान् यः अनुजः वर्तते चतुर्थादि, नाम पौत्रादीनामपि अपत्यभूतः सः अनुजः एवं खलु। कन्याश्चतुर्थादिः युवसंज्ञश्च स्यात्, नाम युवसंज्ञकः भवति इत्यर्थः। समीचीनं। कः व्यत्यासः? तत्र व्यत्यासः नाम किमर्थमिदं सूत्रं तदग्रे उच्यमानमस्ति। व्याख्यात्रा इतोपि स्पष्टीकरणं क्रियमाणं वर्तते। कथयति मृतेष्वपि पित्रादिषु, एवं खलु। प्राक्तनसूत्रे तु किमुक्तं? जीवति तु वंशे युवा, नाम ते वंश्याः जीवावस्थायां भवेयुः। इदानीं ते मृताश्चेदपि ज्येष्ठः भ्राता तु अस्ति, ज्येष्ठः भ्राता जीवन्नस्ति। तस्य एव कस्य? यत् तत्र पौत्रादिः वर्तते चतुर्थे स्थाने, एवं खलु। यद्यपि क्षन्तव्यः, पौत्रादेः अपत्यभूतः यः चतुर्थे स्थाने वर्तते, यद्यपि पौत्रादेः अपत्यभूतः तस्य ज्येष्ठः भ्राता अपि वर्तते। सम्यक्तया सूक्ष्मतया अवगन्तव्यमत्र। पौत्रादेः अपत्यभूतः चतुर्थस्थाने सः ज्येष्ठभ्राता अपि वर्तते, परन्तु तस्य तु युवसंज्ञा न भवति। कुतः? यतः तत्र पितामहादयः जीवावस्थायां न सन्ति, तस्य अपि
युवसंज्ञा तदा यदि ते पितामहादयः जीवावस्थायां सन्ति वा न वा? एवं खलु? पितामह प्रपितामहादयश्च यदि जीवावस्थायां सन्ति, परन्तु चिन्तयन्तु पितामहादयः दिवङ्गताः, तर्हि तत्र तस्य प्रपितामहस्य प्रपौत्रादयः ये सन्ति अत्र चतुर्थे स्थाने उपविष्टाः, तेषु एव यदि कश्चन ज्येष्ठभ्राता जीवन् अस्ति तर्हि तस्य ज्येष्ठस्य यः अनुजः वर्तते, कनीयान् यः वर्तते, तस्य कनीयसः एव तत्र गोत्रसंज्ञा भवति इति। तदेव अत्र उक्तं किं मृतेष्वपि पित्रादिषु ज्येष्ठे भ्रातरि जीवति युवसंज्ञार्थम् इदम् इति। ज्येष्ठभ्राता जीवन् अस्ति, परन्तु तस्य यः अनुजः वर्तते तस्य तथापि युवसंज्ञा भवत्येव। किमर्थम् एतत् सर्वमपि शब्दानाम् अन्वाख्यानाय एव, यतः एताः युवसंज्ञाः निमित्तीकृत्य अत्र विशेषाः अस्माभिः पठनीयाः सन्ति, एतदर्थम्। वा न वा? अतः अत्र एवं रीत्या एतेन सूत्रेण युवसंज्ञायाः द्वितीयः कश्चन प्रकारः अस्माभिः अवगन्तव्यः। समीचीनम्। अतः गतसूत्रे अस्मिन् सूत्रे च कः भेदः तत्र स्पष्टता कर्तव्या। गतसूत्रे तद् प्रपितामहादयः दिवङ्गताः भवन्ति, प्रकृते तु प्रपौत्रादिषु ये वर्तन्ते, नाम पौत्रादीनाम् अपि तेषां दिवङ्गतानां प्रपितामहादीनां पौत्रादिष्वपि प्रपौत्रादिषु यदि कश्चन ज्येष्ठभ्राता अस्ति तर्हि तस्य ज्येष्ठस्य यः कनीयान् वर्तते, अनुजः वर्तते अथवा अनुजाः वर्तन्ते, तेषाम् अपि युवसंज्ञा भवति। प्रपितामहादयः दिवङ्गताः स्युर्नाम इति। प्राक्तनसूत्रे तु तत्र प्रपितामहादयः तत्र जीवदवस्थायामेव स्युः, तदा एव पौत्रादीनाम् अपत्यादि यच्चतुर्थं तेषां तत्र युवसंज्ञा भवति इति भेदः स्पष्टतया अत्र बुद्धौ अस्माभिः स्थापनीयः। समीचीनम्। एतस्य उदाहरणानि यानि सन्ति तानि अपि उदाहरणानि अग्रे अस्माभिः पठिष्यन्ते। अस्तु, उदाहरणानि सर्वाणि अपि अग्रे युगपत् वक्ष्यन्ते। एवञ्च युवसंज्ञाविधायकम् इदं द्वितीयं सूत्रम् अस्माभिः अत्र पठितम्। अधुना वयं तत्र युवसंज्ञाविधायकं तृतीयं सूत्रं पठिष्यामः, परन्तु एतेन सूत्रेण विकल्पेन युवसंज्ञा भवति इति। तर्हि यत् सूत्रद्वयं पूर्वं पठितं तेन सूत्रेण तु नित्यतैव युवसंज्ञा भवति, तद्बुद्धौ स्थापनीयम्। एतेन सूत्रेण तु विकल्पेन भविष्यति, परन्तु पूर्वं यत् सूत्रद्वयं पठितं तयोः निमित्तेषु कश्चन भेदः वर्तते, अस्य सूत्रस्य च निमित्तेषु कश्चन भेदः वर्तते एव। स च कः भेदः तत्तु एतत् सूत्रं पठित्वैव ज्ञास्यते। समीचीनम्। अतः तृतीयं सूत्रम् इदानीं वयम् आरभामहे। तत्र युवसंज्ञाविधायकं विकल्पेन युवसंज्ञाविधायकं यद् वर्तते तत् सूत्रं भवति वान्यस्मिन् सपिण्डे स्थविरतरे जीवति इति। तत्र भवन्तः पदविभागम् आदौ पदपरिचयम् अद्य तावत् पदपरिचयमेव द्रष्टुं शक्ष्यामः, अग्रिमं व्याख्यानम् अग्रिमे पाठे भविष्यति। सूत्रे प्रथमं पदं वर्तते वा, तद् अव्ययं भवति, वयं जानीमः। अग्रिमं पदं वर्तते अन्यस्मिन् इति। अन्यशब्दः वर्तते, सर्वनामशब्दो भवति, अतः सप्तमीविभक्तेः एकवचने अन्यस्मिन् इति प्रयोगः भवति। सप्तमीविभक्तिः वर्तते, एकवचनम् अस्ति। अग्रे सपिण्डे, सपिण्ड इति शब्दस्य सप्तमीविभक्तेः एकवचने सपिण्डे इति भवति। ततः परं स्थविरतरे इत्यत्रापि स्थविरतर इति शब्दस्य
सप्तमीविभक्तेः एकवचनं वर्तते। ततः अग्रे अत्र पदं वर्तते जीवति इति। अतः प्रकृते च तत्र जीवति इति यद्वर्तते तत् क्रियापदं वर्तते, तत्र अवधानं कर्तव्यम्। अतः तद् जीवप्राणधातोः इति तस्य लट्लकारे प्रथमपुरुषस्य एकवचने तद् क्रियापदं भवति इति। यद्यपि जीवत् इति शब्दस्य तत्र शत्रन्तप्रयोगः यः वर्तते सः शत्रन्तप्रयोगः अपि जीवति इत्येवं रूपेण एव श्रूयते, परन्तु भेदः अस्ति। जीवति इति शब्दस्य शत्रन्तप्रयोगः सप्तमीविभक्तेः एकवचने भवति जीवति, यथा गच्छत् गच्छति, जीवत् जीवति, अथवा गच्छन् इति प्रथमाविभक्तिः यदि गच्छति इति सप्तमीविभक्तिः, एवमेव जीवन् इति प्रथमाविभक्तिः यदि जीवति इति सप्तमीविभक्तिः वर्तते। परन्तु तत् शत्रन्तं सः शत्रन्तशब्दस्तु जीवति द्वंशे युवा इत्यत्र सूत्रे। अत्र तु जीवति इति यद् वर्तते खलु तत् पदं शत्रन्तं नास्ति, परन्तु तत् क्रियापदम् अस्ति। लट्लकारे प्रथमपुरुषे एकवचने इदं क्रियापदं भवति। कथं ज्ञायते? तद्व्याख्यानात् ज्ञायते। तच्च व्याख्यानं वयम् अग्रिमे पाठे करिष्यामः। अद्य तावत् पदपरिचयः एव केवलः अस्य सूत्रस्य ज्ञातः। अद्यतनपाठस्य अत्रैव उपसंहरणं क्रियते। एतत् सूत्रविषये विस्तरेण अग्रिमपाठे पठिष्यते। मङ्गलम्। मुनित्रयं नमस्कृत्य उक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते इत्येवं च अपत्याधिकारप्रकरणस्य अस्माकं क्रमे एषः 10मः पाठः सम्पन्नताम् अगात्। नमः सर्वेभ्यः श्रोतृभ्यः।